ॐ श्रीगणेशाय नमः। अथ श्री शिवगौरी स्तोत्र। श्रीनिवासपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छिता तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणाद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। अञ्चत् पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनी माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमस्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुसकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशी नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रेणिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूर्णाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवत्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिवेदितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तं इन्द्रनीलनिभं प्रभुं आत्ममायारतं देवं
अवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयः समवाप्नुयात्। अथ प्रदोषस्तोत्रम्। जय देव जगन्नाथ जय शङ्कर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जय नाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तरसंसार सागरोत्तारण प्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरम् दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर शत्रवः संशयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमारिसन्तापाः शमं यान्तु महीतले सर्वसस्यसमृद्धिश्च भूयात् सुखमया दिशः एवम् आराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा अथ महालक्ष्मी स्तुतिः आदिलक्ष्मी नमस्तेस्तु परब्रह्मस्वरूपिणी यशो देहि धनं देहि सर्वकामाश्च देहि मे संतानलक्ष्मी नमस्तेस्तु पुत्रपौत्रप्रदायिनी पुत्रान् देहि धनं देहि सर्वकामाश्च देहि मे विद्यालक्ष्मी नमस्तेस्तु ब्रह्मविद्यास्वरूपिणी विद्यां देहि कलां देहि सर्वकामाश्च देहि मे धनलक्ष्मी नमस्तेस्तु
सर्वदारिद्र्यनाशिनी धनं देहि श्रियं देहि सर्वकामाश्च देहि मे धान्यलक्ष्मी नमस्तेस्तु सर्वाभरणभूषिते धान्यं देहि धनं देहि सर्वकामाश्च देहि मे मेधालक्ष्मी नमस्तेस्तु कलिकल्मषनाशिनी प्रज्ञां देहि श्रियं देहि सर्वकामाश्च देहि मे गजलक्ष्मी नमस्तेस्तु सर्वदेवस्वरूपिणी अश्वाश्च गोकुलं देहि सर्वकामाश्च देहि मे धीरलक्ष्मी नमस्तेस्तु पराशक्तिस्वरूपिणी वीर्यं देहि बलं देहि सर्वकामाश्च देहि मे जयलक्ष्मी नमस्तेस्तु सर्वकार्यजयप्रदे जयं देहि शुभं देहि सर्वकामाश्च देहि मे भाग्यलक्ष्मी नमस्तेस्तु सौमङ्गल्यविवर्धिनी भाग्यं देहि श्रियं देहि सर्वकामाश्च देहि मे कीर्तिलक्ष्मी नमस्तेस्तु विष्णुवक्षस्थलस्थिते कीर्तिं देहि श्रियं देहि सर्वकामाश्च देहि मे आरोग्यलक्ष्मी नमस्तेस्तु सर्वरोगनिवारिणी आयुर्देहि श्रियं देहि सर्वकामाश्च देहि मे सिद्धलक्ष्मी नमस्तेस्तु सर्वसिद्धिप्रदायिनी सिद्धिं देहि श्रियं देहि सर्वकामाश्च देहि मे सौन्दर्यलक्ष्मी नमस्तेस्तु सर्वालङ्कारशोभिते रूपं देहि श्रियं देहि सर्वकामाश्च देहि मे साम्राज्यलक्ष्मी नमस्तेस्तु भुक्तिमुक्तिप्रदायिनी मोक्षं देहि श्रियं देहि सर्वकामाश्च देहि मे मङ्गले मङ्गलाधारे माङ्गल्ये मङ्गलप्रदे मङ्गलार्थं मङ्गलेशि माङ्गल्यं देहि मे सदा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते शुभं भवतु कल्याणी आयुरारोग्यसम्पदां मम शत्रुविनाशाय दीपज्योति नमोऽस्तुते दीपज्योति नमस्तेस्तु दीपज्योति नमोऽस्तुते अथ लिङ्गाष्टक ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवमुनिप्रवरार्चितलिङ्गं कामदहं करुणाकरलिङ्गं रावणदर्पविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सर्वसुगन्धिसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं
पङ्कजहार सुशोभितलिङ्गम् सञ्चितपापविनाशनलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् देवगणार्चितसेवितलिङ्गम् भावैर्भक्तिभिरेव च लिङ्गम् दिनकरकोटिप्रभाकरलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गम् सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशनलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् सुरगुरुसुरवरपूजितलिङ्गम् सुरवनपुष्पसदार्चितलिङ्गम् परात्परं परमात्मकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् लिङ्गाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। अथ शिवताण्डव स्तोत्र। जटाटवीगलज्ज्वल प्रवाह पावितस्थले गले वलम्ब्य लम्बितां भुजङ्गतुङ्गमालिकाम् डमड्डमड्डमड्डमन्निनादवड्डमरवयम् चकार चण्डताण्डवं तनोतु नः शिवः शिवम् जटाकटाह सम्भ्रम भ्रमन्निलिम्पनिर्झरी विलोलवीचिवल्लरी विराजमानमूर्धनि धगद्धगद्धगज्ज्वलल्ललाटपट्टपावके किशोरचन्द्रशेखरे रतिः प्रतिक्षणं मम धराधरेन्द्रनन्दिनी विलासबन्धुबन्धुर स्फुरद्दिगन्तसन्तति प्रमोदमानमानसे कृपाकटाक्षघोरणि निरुद्धदुर्धरापदि क्वचिद्दिगम्बरे मनो विनोदमेतु वस्तुनि जटाभुजङ्गपिङ्गल स्फुरत्फणामणिप्रभा कदम्बकुङ्कुमद्रव प्रलिप्तदिग्वधूमुखे मदान्धसिन्धुरस्फुरत्वगुत्तरीयमेदुरे मनोविनोदमद्भुतं बिभर्तु भूतभर्तरि सहस्रलोचनप्रभृत्य शेषलेखशेखर प्रसूनधूलिधोरणि विधूसराङ्घ्रिपीठभु भुजङ्गराजमालया निबद्धजाटजूटकः श्रियै चिराय जायतां चकोरबन्धुशेखरः ललाटचत्वरज्ज्वलद्धनञ्जयस्फुलिङ्गभा निपीतपञ्चसायकं नमन्निलिम्पनायकम् सुधामयूखलेखया विराजमानशेखरम् महाकपालिसम्पदे शिरोजटालमस्तु नः करालभालपट्टिका धगद्धगद्धगज्ज्वल धनञ्जयाहुतिकृत प्रचण्डपञ्चसायके धराधरेन्द्रनन्दिनी कुचाग्रचित्रपत्रक प्रकल्पनैकशिल्पिनी त्रिलोचने रतिर्मम नवीनमेघमण्डली निरुद्धदुर्धरस्फुरत् कुहूनिशीथिनीतमः प्रबन्धबद्धकन्धरः निलिम्पनिर्झरीधरस्तनोतु कृत्तिसिन्धुरः कलानिधानबन्धुरः श्रियं जगद्धुरन्धरः प्रफुल्लनीलपङ्कज प्रपञ्चकालिमप्रभा
वलम्बिकण्ठकन्दली रुचिप्रबद्धकन्धरम् स्मरच्छिदं पुरच्छिदं भवच्छिदं मखच्छिदं गजच्छिदान्धकच्छिदं तमन्तकच्छिदं भजे अखर्व सर्वमङ्गला कलाकदम्बमञ्जरी रसप्रवाहमाधुरी विजृम्भणा मधुरतम् स्मरान्तकं पुरान्तकं भवान्तकं मखान्तकं गजान्तकान्धकान्तकं तमन्तकान्तकं भजे जयत्वदभ्रविभ्रम भ्रमद्भुजङ्गमश्वसत् विनिर्गमत्क्रमस्फुरत् करालभालहव्यवाट् धिमिद्धिमिद्धिमिध्वनन् मृदङ्गतुङ्गमङ्गल ध्वनिक्रमप्रवर्तित प्रचण्डताण्डवः शिवः दृशिद्विचित्रतल्पयोर्भुजङ्गमौक्तिकस्त्रयोर्गरिष्ठरत्नलोष्ठयोः सुहृद्विपक्षपक्षयोः तृणारविन्दचक्षुषोः प्रजामही महेन्द्रयोः समं प्रवर्तयन्मनः कदा सदा शिवं भजे कदा निलिम्पनिर्झरि निकुञ्जकोटरे वसन् विमुक्तदुर्मतिः सदा शिरःस्थमञ्जलिं वहन् विमुक्तलोललोचनो ललामभाललग्नकः शिवेति मन्त्रमुच्चरन् कदा सुखी भवाम्यहम् इमं हि नित्यमेव मुक्तमुत्तमोत्तमं स्तवम् पठन् स्मरन् ब्रुवन्नरो विशुद्धिमेति सन्ततम् हरे गुरौ सुभक्तिमासु याति नान्यथा गतिम् विमोहनं हि देहिनां सुशङ्करस्य चिन्तनम् पूजावसानसमये दशवक्त्रगीतं यः शम्भुपूजनपरं पठति प्रदोषे तस्य स्थिरां रथगजेन्द्रतुरङ्गयुक्तां लक्ष्मीं सदैव सुमुखीं प्रददाति शम्भुः श्रीशाम्ब सदाशिवार्पणमस्तु श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणाद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः अञ्चत् पञ्चशिखोच्च मञ्च निकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसं गौरीं कुलालापिनी माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम्
अपराजितनामधेयमस्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् अरुणाभः परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूडाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुसकला भरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशी नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूर्णाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीतिकरं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवत्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिवेदितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तम् इन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवम् अवधूतं दिगम्बरम् भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणम् ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयः समवाप्नुयात्। अथ प्रदोषस्तोत्रम्। जय देव जगन्नाथ जय शङ्कर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्यनिराधार जय विश्वम्भराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्धशेखर जय कोट्यर्कसङ्काश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जन जय नाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तरसंसार सागरोत्तारण प्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा
रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर। दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वा प्रार्थयेद्देवमीश्वरम्। दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शङ्कर। शत्रवः संशयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः। दुर्भिक्षमारिसन्तापाः शमं यान्तु महीतले सर्वसस्यसमृद्धिश्च भूयात् सुखमया दिशः। एवम् आराधयेद्देवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। अथ महालक्ष्मी स्तुतिः। आदिलक्ष्मी नमस्तेस्तु परब्रह्मस्वरूपिणी यशो देहि धनं देहि सर्वकामाश्च देहि मे। सन्तानलक्ष्मी नमस्तेस्तु पुत्रपौत्रप्रदायिनी पुत्रान् देहि धनं देहि सर्वकामाश्च देहि मे। विद्यालक्ष्मी नमस्तेस्तु ब्रह्मविद्यास्वरूपिणी विद्यां देहि कलां देहि सर्वकामाश्च देहि मे। धनलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यनाशिनी धनं देहि श्रियं देहि सर्वकामाश्च देहि मे। धान्यलक्ष्मी नमस्तेस्तु सर्वाभरणभूषिते धान्यं देहि धनं देहि सर्वकामाश्च देहि मे। मेधालक्ष्मी नमस्तेस्तु कलिकल्मषनाशिनी प्रज्ञां देहि श्रियं देहि सर्वकामाश्च देहि मे। गजलक्ष्मी नमस्तेस्तु सर्वदेवस्वरूपिणी अश्वाश्च गोकुलं देहि सर्वकामाश्च देहि मे। धीरलक्ष्मी नमस्तेस्तु पराशक्तिस्वरूपिणी वीर्यं देहि बलं देहि सर्वकामाश्च देहि मे। जयलक्ष्मी नमस्तेस्तु सर्वकार्यजयप्रदे जयं देहि शुभं देहि सर्वकामाश्च देहि मे। भाग्यलक्ष्मी नमस्तेस्तु सौमङ्गल्यविवर्धिनी भाग्यं देहि श्रियं देहि सर्वकामाश्च देहि मे। कीर्तिलक्ष्मी नमस्तेस्तु विष्णुवक्षस्थलस्थिते कीर्तिं देहि श्रियं देहि सर्वकामाश्च देहि मे। आरोग्यलक्ष्मी नमस्तेस्तु सर्वरोगनिवारिणी आयुर्देहि श्रियं देहि सर्वकामाश्च देहि मे। सिद्धलक्ष्मी नमस्तेस्तु सर्वसिद्धिप्रदायिनी
सिद्धिं देहि श्रियं देहि सर्वकामाश्च देहि मे। सौन्दर्यलक्ष्मि नमस्तेस्तु सर्वालङ्कारशोभिते। रूपं देहि श्रियं देहि सर्वकामाश्च देहि मे। साम्राज्यलक्ष्मि नमस्तेस्तु भुक्तिमुक्तिप्रदायिनी। मोक्षं देहि श्रियं देहि सर्वकामाश्च देहि मे। मङ्गले मङ्गलाधारे माङ्गल्ये मङ्गलप्रदे मङ्गलार्थं मङ्गलेशि माङ्गल्यं देहि मे सदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। शुभं भवतु कल्याणी आयुरारोग्यसम्पदां। मम शत्रुविनाशाय दीपज्योति नमोऽस्तुते। दीपज्योति नमस्तेस्तु दीपज्योति नमोऽस्तुते। अथ लिङ्गाष्टकम्। ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। देवमुनिप्रवरार्चितलिङ्गं कामदहं करुणाकरलिङ्गं रावणदर्पविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। सर्वसुगन्धिसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। देवगणार्चितसेवितलिङ्गं भावैर्भक्तिभिरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदार्चितलिङ्गं परात्परं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। लिङ्गाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। अथ शिवताण्डवस्तोत्र। जटाटवीगलज्वलप्रवाहपावितस्थले गले वलम्ब्यलम्बिताम्भुजङ्गतुङ्गमालिकाम् डमड्डमड्डमड्डमन्निनादवड्डमरवयम् चकार चण्डताण्डवं तनोतु नः शिवः शिवम्। जटाकटाह सम्भ्रम भ्रमन्निलिम्पनिर्झरी विलोलवीचिवल्लरी विराजमानमूर्धनि धगद्धगद्धगज्ज्वलल्ललाटपट्टपावके
किशोरचन्द्रशेखरे रतिः प्रतिक्षणं मम धराधरेन्द्रनन्दिनी विलासबन्धुबन्धुर स्फुरद्दिगन्तसन्तति प्रमोदमानमानसे कृपाकटाक्षघोरणि निरुद्धदुर्धरापदि क्वचिद्दिगम्बरे मनो विनोदमेतु वस्तुनि जटाभुजङ्गपिङ्गल स्फुरत्फणामणिप्रभा कदम्बकुङ्कुमद्रव प्रलिप्तदिग्वधूमुखे मदान्धसिन्धुरस्फुरत्वगुत्तरीयमेदुरे मनोविनोदमद्भुतं बिभर्तु भूतभर्तरि सहस्रलोचनप्रभृत्य शेषलेखशेखर प्रसूनधूलिधोरणि विधूसराङ्घ्रिपीठभु भुजङ्गराजमालया निबद्धजाटजूटकः श्रियै चिराय जायतां चकोरबन्धुशेखरः ललाटचत्वरज्वलद्धनञ्जयस्फुलिङ्गभा निपीतपञ्चसायकं नमन्निलिम्पनायकम् सुधामयूखलेखया विराजमानशेखरम् महाकपालिसम्पदे शिरोजटालमस्तु नः करालभालपट्टिका धगद्धगद्धगज्ज्वल धनञ्जयाहुतिकृत प्रचण्डपञ्चसायके धराधरेन्द्रनन्दिनी कुचाग्रचित्रपत्रक प्रकल्पनैकशिल्पिनी त्रिलोचने रतिर्मम नवीनमेघमण्डली निरुद्धदुर्धरस्फुरत् कुहूनिशीथिनी तमः प्रबन्धबद्धकन्धरः निलिम्पनिर्झरीधरस्तनोतु कृत्तिसिन्धुरः कलानिधानबन्धुरः श्रियं जगद्धुरन्धरः प्रफुल्लनीलपङ्कज प्रपञ्चकालिमप्रभा वलम्बिकण्ठकन्दली रुचिप्रबद्धकन्धरम् स्मरच्छिदं पुरच्छिदं भवच्छिदं मखच्छिदं गजच्छिदान्धकच्छिदं तमन्तकच्छिदं भजे अखर्व सर्वमङ्गला कलाकदम्बमञ्जरी रसप्रवाहमाधुरी विजृम्भणा मधुरतम् स्मरान्तकं पुरान्तकं भवान्तकं मखान्तकं गजान्तकान्धकान्तकं तमन्तकान्तकं भजे जयत्वदभ्रविभ्रम भ्रमद्भुजङ्गमश्वसत् विनिर्गमत्क्रमस्फुरत् करालभालहव्यवाट् धिमिद्धिमिद्धिमिध्वनन् मृदङ्गतुङ्गमङ्गल ध्वनिक्रमप्रवर्तित प्रचण्डताण्डवः शिवः दृशिद्विचित्रतल्पयोर्भुजङ्गमौक्तिकस्त्रजोर् गरिष्ठरत्नलोष्ठयोः सुहृद्विपक्षपक्षयोः तृणारविन्दचक्षुषोः प्रजामही महेन्द्रयोः समं प्रवर्तयन्मनः कदा सदा शिवं भजे कदा निलिम्पनिर्झरि निकुञ्जकोटरे वसन् विमुक्तदुर्मतिः सदा शिरःस्थमञ्जलिं वहन् विमुक्तलोललोचनो ललामभाललग्नकः शिवेति मन्त्रमुच्चरन् कदा सुखी भवाम्यहम् इमं हि नित्यमेव मुक्तमुत्तमोत्तमं स्तवम्
पठन् स्मरन् ब्रुवन्नरो विशुद्धिमेति सन्ततम् हरे गुरौ सुभक्तिमासु याति नान्यथा गतिम् विमोहनं हि देहिनां सुशङ्करस्य चिन्तनम् पूजावसानसमये दशवक्त्रगीतम् यः शम्भुपूजनपरं पठति प्रदोषे तस्य स्थिरां रथगजेन्द्रतुरङ्गयुक्तां लक्ष्मीं सदैव सुमुखीं प्रददाति शम्भुः श्रीशाम्ब सदाशिवार्पणमस्तु।